कामेश्वरो मयि पुष्टिम् धत्तः पुष्यति पुष्यति धत्तः पुष्टिम् पुष्टिम् धत्तः पुष्यति धत्तः पुष्यति पुष्यति धत्तो धत्तः पुष्यति प्रजया पुष्यति पुष्यति प्रजया पशुभिः पशुभिः प्रजया पुष्यति पुष्यति प्रजया पशुभिः पशुभिः तेन वयम् भगवन्तः स्याम तन्वाजो नमन्ता तैव तन्नः ऋषभाङ्गड एव दैव तन्नः श्रीजितु विजयत सर्वदाम्राज्यलक्ष्मीः श्रीवर्चस्वमायुष्यमारोग्यमाविधा स्वभावानम् महीयते धान्यम् धनम् वशम् बहुपत्र लाभम् दीर्घमायुः श्रियः कान्ताय कल्याणनिभजे निधयेऽर्थिना श्रीवेङ्कटनिवासाय श्रीनिवासाय Thank you.